नमो नमः। सुप्रभातं। मङ्गलश्लोकेन आरम्भः। ॐ ब्रह्मा रुद्रकुमारः हरिवरुणयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यो सरस्वत्युदधियुगनगाः वायुरुर्विभुजङ्गाः सिद्धानद्योऽश्विनौ श्रीः दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः पान्तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मेदं तन्त्रैपञ्चभिरेतच्चकार सुमनोहरं शास्त्रम्। तर्हि गतवर्गे वयं पठन्तः आस्म अत्र किं चेत् कथा आरभ्यते यत्र सोमिलकः नाम कौलिकः वसति इत्यारभ्य वयं पठितवन्तः। वस्त्राणां तन्तुवायः पुनः रञ्जनलेपनं वस्त्राणां विविधरागलेपनम् इत्यादि करोति कौलिकः इति। कस्मिंश्चित् अधिष्ठाने नाम स्थाने प्रदेशे सोमिलकः नाम कौलिकः। एतत् कथा कथाम् एतां कः वदति भवन्तः स्मरन्ति वा? वदतु कृपया। स्मरन्ति वा? कोऽपि कापि वदतु, कोऽपि वदतु कृपया। अस्तु। भवन्तः स्मरन्ति मन्तरकः नाम कूर्मः हा, स्मरन्ति? अतः स सः एव हिरण्यकम् उद्दिश्य वदति अत्र निस्सङ्कोचेन अत्र निवसतु। वदतु भव्यं महोदय, भवती वदतु। अधुना स्मृतं महोदय। आम्, अन्ये स्मरति? अस्तु। आं महोदय। हा, सम्यक् सम्यक्। तर्हि एतावत् पर्यन्तं धनस्य विषये हिरण्यकः वदति स्म। इत्युक्ते काकं च कूर्मकं मन्थरकम् इति कूर्मः अपि। तदनन्तरम् आश्चर्यं प्राप्नोति एतत् सर्वं श्रुत्वा धनस्य कियत् आवश्यकं भवति, प्राणान् त्यक्त्वा अपि धनसम्पादनम् आवश्यकं भवति। पुनः धनम् अस्मान् कदापि न पञ्चपदी अपि अनुसरति अस्मान्, यदा वयं मृत्युकाले यमेन सह गच्छामः इति तदपि वक्ष्यति एषः हिरण्यकः, उभयमपि। एतेन धनविषये अस्माकं अ, कियत् मुख्यमपि जानीमः, पुनः अतीव आसक्तिः अपि न भवेत् इत्यपि जानीमः। तत् उभयमपि बोधयति एषः विष्णुशर्मा कथामाध्यमेन। तदनन्तरं अत्र मन्त्रः किञ्चित् स्मरणार्थं किञ्चित् वक्ष्यामि अत्र। अ, कुत्रचित् अत्र अस्ति। पुंसो यमान्तं व्रजोऽपि निष्ठुरैः एतैः धनैः पञ्चपदी न दीयते इत्यपि अस्ति। पुनः हम्म, अग्रे गच्छामः। तर्हि अत्रैव तिष्ठतु, अ, अस्माभिः सह जलाशयसमीपे तिष्ठतु इति मन्त्रकः वदति। तदनन्तरं लक्ष्मीः स्वयं कथं मार्गति इत्यपि वयं दृष्टवन्तः। इत्युक्ते उत्साहसम्पन्नम् अदीर्घसूत्रं क्रियाविधिज्ञं व्यसनेषु असक्तं शूरं कृतज्ञं दृढसौहृदं च लक्ष्मीः स्वयं मार्गते
वासहेतोः इत्यपि दृष्टवन्तः। मार्गते पदस्यापि भव्यमहोदयः प्रश्नः आसीत्, तत्रापि वयं द्रष्टुं शक्नुमः। इदानीम् अष्टाध्यायी.com तत्रापि वयं द्रष्टुं शक्नुमः, यत्र धातुपाठः अस्ति किल, धातुपाठमध्ये मार्गति इति वयं तत्र स्थापयामश्चेत् मार्गधातोः अस्ति किल, तथैव अत्र अस्ति, तदपि वयं दृष्टवन्तः गतवर्गे, मार्गति मार्गेति इति। एवं वयं गतवर्गे एतत् सर्वं पठित्वा इदानीम् अत्र आगतवन्तः। इत्युक्ते लक्ष्मी कथं वासहेतोः, वास मम कुत्र इति मार्गमाणा सा लक्ष्मी एवम् एतादृशशूरम् एव अन्विष्यति इति वयं दृष्टवन्तः। धीरं शूरं तादृशमनुष्यमेव इति। अपरं प्राप्तः अपि अर्थः कर्मप्राप्त्या नश्यति। इदानीं धनं प्राप्तः अपि धनं किं भवति, ओ कार्याणि सन्ति इति कर्मप्राप्त्या पुनः व्ययं भवति, पुनः नश्यति इत्येव तत्र उक्तं। तदेतावन्ति दिनानि त्वदीयम् आसीत्, मुहूर्तमपि अनात्मीयं भोक्तुं न लभ्यते। यदि अस्माकं न भवति तद् मुहूर्तमपि वयं भोक्तुं न शक्नुमः इत्यपि वयं दृष्टवन्तः। स्वयम् आगतमपि विधिना अपह्रियते इति आश्चर्यं। धनस्य विषये लक्ष्मी कथं भवति लोके जीवने इति आश्चर्यं तत्। स्वयम् आगतमपि विधिना कथं गच्छति विधिकारणेन इत्यपि आश्चर्यम्। अर्थस्य उपार्जनं कृत्वा कदाचित् किं भवति, धनस्य उपार्जनं कृत्वा अपि नैव भोगं समश्नुते, भोगमपि सम्यक् प्राप्तुमपि न शक्नुमः इति अस्ति। कथं तत् आश्चर्यं चेत् एका कथा वर्तते इति कूर्मकः मन्तरकः हिरण्यकं वदति स्म। अरण्यं महद् आसाद्य मूढः सोमिलकः यथा, यथा सोमिलकः अतीव धनस्य उपार्जनं कृत्वापि किञ्चिदपि, इत्युक्ते सर्वं तत् धनं सर्वम् अपि भोगं अनुभवितुं न शक्नोति इति अस्ति। कथमेतत् इति हिरण्यकः मन्तरकं पृच्छति। इदानीं सोमिलकस्य कथा आरभ्यते अत्र। कस्मिंश्चित् अधिष्ठाने सोमिलको नाम कौलिकः वसति स्म। स च अनेकविधपट्टरचनारञ्जितानि पार्थिवोचितानि सदैव वस्त्राणि उत्पादयति। एतत् तस्य कार्यं, वस्त्राणाम् उत्पादनकार्यमेव। परन्तु सामान्यवस्त्राणि उत्पादयति वा, अथवा महार्हाणि महार्घाणि पार्थिवोचितानि, महार्हाणि इत्युक्ते एक्स्पेन्सिव्, महार्घाणि है क्वालिटि, है क्वालिटि है एक्स्पेन्सिव् इति। पार्थिवोचितानि, ये राजानः महाराजानः उत्सवेषु ये धरन्ति वस्त्राणि, तादृशपार्थिवोचितानि वस्त्राणि सः उत्पादयति, निर्माति च, एवं वयं श्रुतवन्तः। इदानीं कीदृशपार्थिवोचितानि इत्युक्ते अनेकविधपट्टरचनारञ्जितानि। रञ्जितानि नाम विविध विविधरञ्जितानि इत्युक्ते कलर्फुल्, वेरियस् कलर्स् इन् ब्यूटिफुल् वेरियस् कलर्स्। रचना इत्युक्ते आर्किटेक्चरल्, the design, rachana is basically design. So well designed, colorful iti artha asti. Great design, great colors iti artha asti. Patta ityukte vastram. Vividha, vidha, aneka vidha is like designs, various colors, various types of cloths. So you can imagine, that's why Panchatantram is like so amazing how it will, how these words are used then, and it will help us to use now also. अनेकविधपटरचना रञ्जितानि पार्थिवोचितानि सदैव वस्त्राणि उत्पादयति, तावत् पर्यन्तं वयं पठितवन्तः। इदानीं परं तस्य च परन्तु तस्य च अनेकविधपट्टरचना निपुणस्य, सहजतया तस्य
Anekavidha patta rachana means his design, the designs he knows, the types of cloth he makes, his expertise, nipuna is expertise. Anekavidha patta rachana nipunasya api na bhojanachadhanat न भोजन आच्छादन अभ्यधिकं कथमपि अर्थमात्रं सम्पद्यते इत्युक्ते यावत् भोजनम् आच्छादनं फुड् एण्ड् शेल्टर् यावत् भोजनम् आच्छादनम् आवश्यकं तावदेव तस्य समीपे भवति धनं तस्मात् अधिकं किञ्चित् अपि न सम्पद्यते इत्युक्ते कदापि न भवति अधिकं the exactly how much he needs for food and shelter, that much only he gets. Na bhojana achadana abhyadikam katamapi arthamatram na sampadyate. Na vyavahita sambandha. It's called vyavahita sambandha. Means although na is far away from sampadyate, vyavahita is far away from the word. Tadapi sambandha vartate tatra. न संपद्यते अर्थमात्रं न संपद्यते भोजनाच्छादनाभ्यादिकं कथमपि कथमपि इत्युक्ते under any circumstance that doesn't happen. How that doesn't happen is आश्चर्यं. The katha is interesting only when it is आश्चर्यं. How it is the wonder is agre vakshati sa. Atha. So this is how his days go by. His life is going on. अथ अन्ये तत्र सामान्यकौलिकाः अपि भवन्ति परन्तु तेषां तु स्थूलवस्त्रसम्पादनविज्ञानमेव भवति स्थूलवस्त्रम् इत्युक्ते लैक् ए नाट् फैन् डिसैन् फैन् क्वालिटि रचना तादृश विविधरचना निपुणं न भवति स्थूल इस् लैक् one simple color entire saree or entire cloth like that. So simple things they can know. Stula is like a general things, big, not sukshma, fine design, not like that. Stula vastra sampadana vijnaninaha te, parantu te katham mahardi sampannaha bhavanti iti आश्चर्य अन्ये तत्र भवन्ति ते तु सामान्यकौलिकाः तेषां निपुणः अपि स्थूलवस्त्रसम्पादनविज्ञानिनः ते परन्तु कथं ते महार्घसम्पन्नाः भवन्ति इति आश्चर्यं तान् अवलोक्य निरुत्साहं भवति एव किल अहं एतावत् ज्ञानमस्ति मम एतावत् कष्टम् अनुभवामि कथम् अन्ये धनसम्पन्नाः भवन्ति कथम् अहं धनविहीनः अस्मि इत्युक्ते अधिकं धनं मम समीपे किमर्थं नास्ति इति तस्य विषादं भवति तान् सर्वान् अवलोक्य सः स्वभार्यामाह प्रिये पश्य एतान् स्थूलपट्टकारकान् स्थूलपट्ट इत्युक्ते वस्त्र कारकान् इत्युक्ते ये निर्मान्ति ते कारकान् धनकनकसमृद्धान् धनकनकसमृद्धान् कथं ते इति अहं तदर्थं तत् इत्युक्ते तस्मात् कारणात् तत् अधारणकं मम एतत् स्थानम् अधारणकम् इत्युक्ते धारणं यावत् आवश्यकं तावत् धारणं न ददाति एतत् स्थलम् इति स्थलं स्थानस्य निन्दां करोति सः दिक् स्थानम् इति वत् अधारणकं मम एतत् स्थानम् इति तत् तत् इत्युक्ते तस्मात् कारणात् तत् अन्यत्र उपार्जनाय गच्छामि अन्यत्र दूरदेशं गच्छामि इति दूरदेशं गच्छामि चेत् धनसम्पादनं भवति इति तस्य निर्णयः भवति इदानीं तं निर्णयं निवेदयति स्वभार्यां निवेदयति प्रिये एतत् मम चिन्तनम् इति अहं चिन्तयामि इति वदति सा किं वदति सा प्राह भोः प्रियतमा मिथ्या प्रलपितम् इति वदति एतत् यत् उक्तं प्रलपितं नाम उक्तं यत् भवता तत् मिथ्या तत् सत्यं नास्ति इति एव वदति तत् भ्रान्तियुक्तं वचनमेव इति वदति तद्
यत् अन्यत्र गतानां धनं भवति इति मिथ्या प्रलिपितम्। अत्रापि धनं सम्पादितुम् एवमेव जीवनं गच्छति चेदपि सम्पादितुं शक्नुमः इति सा चिन्तयति। यतोहि किमर्थं दूरं गच्छति इत्यपि तत्र अन्तर्गतम् अस्ति भावं। स्वस्थाने न भवति इति मिथ्या इति वदति। अन्यत्र अन्यत्र गतानां धनं भवति, स्वस्थाने न भवति। एतत् सर्वं मिथ्या प्रलपितम् एतत् इति वदति। किम् एतत्? यत् मिथ्या प्रलपितम् एतत् यत् अन्यत्र गतानां धनं भवति इति, स्वस्थाने न भवति इति, एतत् सर्वं मिथ्या प्रतिवदति। अग्रे किं वदति? उक्तं च। इदानीं किञ्चित् सुभाषितम्। अत्र पुनः भवन्तः स्मरन्तु, किं करोति विष्णुशर्मा? हि पुट्स् टु आपोसिट् भावास्। लैक् भार्या इदानीम् एकं वदति, सौमिलकः एकं वदति. So they're saying two opposite things, but they both are right. That is the wonder of Vishnu Sharma. That is exactly what he does in various instances. And then Madhye, again, this is the analogy of two banks of the river, and the knowledge flows in between the two banks. So he puts us in between these two, and then he makes us, he makes us think in between these two boundaries. भार्या यत् वदति, पुनः सौमिलकः यत् वदति, तन्मध्ये अस्माकं ज्ञानोत्पादनं भवति तन्मध्ये। एवम् अत्रापि पश्यन्तु, तत् आश्चर्यं कथं सा विष्णुशर्मा स्थापयति इति। भवन्तः अपि यदा पुस्तकम् एतत् पठन्ति तदा अपि भवन्तः द्रष्टुं शक्नुवन्ति एतत् कथं विष्णुशर्मा, तस्य विष्णुशर्मणः प्रतिभा, काव्यरचने तस्य प्रतिभा कथं, पञ्चतन्त्रस्य काव्यवैशिष्ट्यं किम् इति भवन्तः अपि द्रष्टुं शक्नुवन्ति। इदानीं भार्या वदति, उक्तं च उत्पतन्ति यद् आकाशे निपतन्ति महीतले पक्षिणां तदपि प्राप्य न आदत्तम् उपतिष्ठति इति। इत्युक्ते पूर्वजन्मनि यत् अस्माकं न प्राप्यते तद् इदानीं किमपि वयं नूतनं किमपि वयं किं न आदत्तं, यत् पुरा कृतं पुण्यकर्मणा यत् प्राप्तं भवति तदेव वयम् अनुभवामः। न आदत्तम् इत्युक्ते यत् पूर्वं पूर्वजन्यपुण्यकर्मणा यत् न प्राप्तं तत् कथं तिष्ठति, न उपतिष्ठति इति वदति। प्राप्य इति, यथा यति यत् उत्पतन्ति आकाशे निपतन्ति महीतले पक्षिणां तदपि तथैव इति उक्तं। कथम् इति ममापि आश्चर्यमस्ति एतत्। हा, इत्युक्ते पूर्वजन्मनि यत् यत् भवति अ, तदेव प्राप्नुमः इति एव तत्र अर्थः अस्ति। अग्रे न हि भवति यन्न भाव्यं भवति च भाव्यं विनापि यत्नेन करतलगतमपि नश्यति यस्य तु भवितव्यता नास्ति इति अस्ति अत्र। इदानीं यन्न भाव्यम् एतदपि विदुरेणापि उक्तं पूर्वं धृतराष्ट्रसमीपे सकाशे एतत् सर्वम्। एतदपि नीतिशास्त्रे परम्परया आगतम् एतत्। न हि भवति यन्न भाव्यं भवति च भाव्यं विनापि यत्नेन। इत्युक्ते एतत् सर्वम् अस्मिन् जन्मनि किमर्थं तथा भवति चेत् पूर्वजन्म अस्माकं कार्याणि यत् यत् भवन्ति तदनुसृत्य यत् भाव्यं भवति तदेव भवित तदेव भवति। न हि भवति यन्न भाव्यं, यत् न भवितव्यं भवति तत् न भवति, यत् भवितव्यं भवति तदेव निश्चयेन भवति, प्रयत्नेन विनापि भवति कदाचित् इति अत्र भवति। पुनः करतलगतमपि नश्यति धनम् अथवा किमपि यस्य तु भवितव्यता नास्ति, यस्य तु भवितव्यता नास्ति
तत् करतलगतमपि विनश्यति। एतत् सर्वं प्रयत्नपूर्वकं भवितव्यं जीवनम् इति अस्ति, परन्तु दट् इस् आन् द वन् सैड् आफ् द बेङ्क् आफ् रिवर्, दिस् इस् आन् द अदर् सैड् आफ् द बेङ्क् आफ् रिवर्, बट् दिस् डस् नाट् मीन् that nobody should make any effort. So that is why he puts us between the two banks of this river of the knowledge. You know, he builds this now two banks for our. इदानीम् अग्रे सा वदति एतत् सर्वं सत्यमस्ति, परन्तु दिस् डस् नाट् मीन् दट् वन् शुड् नाट् मेक् एन् एफर्ट्. So that's why he goes back to the other bank again quickly. You will see that in little bit later. पुनः एषा वदति कथं चेत् पूर्वजन्म कृतं कर्म कथम् अस्मान् अनुगच्छति कथम् इति एतदपि विदुरनीतिशास्त्रे अस्ति। यथा धेनुसहस्रेषु वत्सः विन्दति मातरं तथा पुराकृतं कर्म कर्तारम् अनुगच्छति इति अपि बहु प्रसिद्धं श्लोकमस्ति एतत्। एतदपि अस्माकं भारतदेशे पूर्वकाले गोपालाः भवन्ति किल, गोपालः अरण्ये धेनुः नीत्वा पुनः आगच्छति। सहस्रधेनवः पुनः अरण्यं गत्वा तत्र सर्वं खादित्य तृणानि सर्वाणि तत्र गत्वा विहारं कृत्वा ते पुनः आगच्छन्ति। ते सर्वे यदा ते धेनवः ताः सर्वाः आगच्छन्ति तदा तत् आश्चर्यं भवति कथं वत्सः सहस्रेषु धेनुषु अपि कथं साक्षात् गच्छति मातरं प्रति इति आश्चर्यमस्ति। इत्युक्ते तत्र भ्रान्तिः न भवति, कुत्र अस्ति मम माता इति भ्रान्तिः किमपि न भवति, स्ट्रैट् लैन् गच्छति, नो कर्व् नथिङ्ग्, like no trying, no effort, nothing. So that is a wonder. How that happens in nature is a wonder. That is what our paramparaya tadeva uktamasti. एवं तत् अनुभवनः अस्ति अस्माकं पूर्वजाः ते सर्वे एतत् जानन्ति, अतः एव एतत् बहु प्रसिद्धमस्ति। इत्युक्ते लोके तत् यथा आश्चर्यं भवति तथा एव पुराकृतं कर्म कर्म अस्मान् कर्तारम् अनुगच्छति। वयं इदानीं वेस्टर्न् वर्ल्ड् इदानीम् अत्रत्य देशीयाः किं चिन्तयन्ति, यत् अहं कृतवान् तत् कोऽपि न दृष्टवान्, अहं पापं करोमि वा पुण्यं करोमि वा कः पश्यति, पर्यवसानं कथं भवति इति ते चिन्तयन्ति, ते भ्रान्ति प्राप्नुवन्ति। So this is exactly what Vishnu Sharma teaches us, that there is a consequence. पर्यवसानं भवति, कर्म यत् वयं कुर्मः तस्य पर्यवसानं भवति इत्येव अस्मान् बोधयति। नीतिशास्त्रं सर्वं तथैव अस्ति। बहवः जनाः एतत् न जानन्ति, कोऽपि न पश्यति चेत् किमपि कर्तुम् अहं शक्नोमि इति न तथा चिन्तयन्ति, परन्तु यत् धर्म्यं, यत् कर्तव्यं, यत् उचितं तदेव, यत् पुण्यं तदेव वयं कुर्मः इति। एवं पुराकृतं कर्म कर्तारम् अनुगच्छति। न केवलं तत्, शेते शेते इत्युक्ते अत्र दर्शयामि, शेते इत्युक्ते भवतां सर्वेषां शेते शेते इति अस्ति, अत्र शी धातु अस्ति, आत्मनेपदी धातु, तत्र शयनं करोति इत्येव शेते शयाते शेरते इति बहुवचनं तत्र शेते। इदानीं कः शेते इत्युक्ते कर्म पुराकृतं कर्म एव अस्माकं पापं वा पुण्यं वा तत् पर्यवसानं कथं शयानेन सह शेते। यदि वयं शयनं कुर्मः तदानीम् अस्माभिः सह पुराकृतं कर्म अपि शेते इति अर्थः अस्ति। शेते शयानेन सह, शयानेन सह शेते, पुनः अनुगच्छति, गच्छन्तम् अनुगच्छति पुनः। आश्चर्यम् एतत् सर्वं।
कथं पुराकृतं कर्म शयानेन सह शेते कथं गच्छन्तम् अनुगच्छति नराणां प्राक्तनं कर्म तिष्ठेत् तु अथ सहात्मना आत्मना सह तिष्ठेत् पुरा प्राक्तनं कर्म नराणाम् इत्युक्ते मनुष्याणाम् अस्माकं सर्वेषामपि इति नीतिशास्त्रम् एतत् अस्ति पुनः न केवलं तत् यथा छाया आतपः छाया भवति यत्र सूर्यस्य आलोकः भवति आतपः भवति तदा छाया भवति किल यदि मेघाः भवन्ति अथवा आ, भवनानि भवन्ति तत्र छाया न भवति किल मनुष्यस्य यत्र सूर्यस्य आतपः भवति तत्रैव छाया भवति इत्युक्ते छाया आतपः नित्यं सुसम्बद्धौ भवति परस्परम् एवं कर्म च कर्ता च संश्लिष्टौ इतरेतरं संश्लिष्टौ नाम यथा आलिङ्गनं भवति तथा संश्लिष्टौ भवति इतरेतरं तथा सर्वदा तथा भवति इत्युक्ते एकम् एकं विहाय अन्यः न तिष्ठति इत्येव संश्लिष्टौ इतरेतरम् इति तर्हि वयम् एतत् श्लोकत्रयं वयं सर्वे वदामः यतोहि श्लोकत्रयम् एतत् प्रसिद्धम् अस्ति तस्मात् कारणात् वयं सर्वे वदामः सर्वे वदामः इत्युक्ते किञ्चित् ममापि साहाय्यम् अत्र भवेत् यतोहि किञ्चित् अहं वदामि अनुवदन्तु तेन मिलित्वा वक्तुं शक्नुमः सिद्धाः भवन्तु सर्वे आम् अस्तु यथा धेनुसहस्रेषु यथा यथा धेनुसहस्रेषु वत्सो विन्दति मातरं वत्सो विन्दति मातरम् तथा पुरा कृतं कर्म तथा पुरा कृतं कर्म कर्तारम् अनुगच्छति कर्तारम् अनुगच्छति चेते सहशयानेन शेते सह शयानेन गच्छन्तम् अनुगच्छति गच्छन्तमनुगच्छति नराणां प्राक्तनं कर्म नराणां प्राक्तनं कर्म तिष्ठेत्वथ सहात्मना तिष्ठेत्वथ सहात्मना यथा छायातपौ नित्यं यथा छायातपो नित्यं सुसम्बद्धौ परस्परं सुसम्बद्धौ परस्परम् एवं कर्म च कर्ता च एवं कर्म च कर्ता च संश्लिष्टा वितरेतरं संशिष्टा वितरेतरम् संश्लिष्टौ प्लस इतरेतरं संशिष्टा वितरेतरं पुनः यान्तवान्त्यदेश पुनः इदानीं पङ्क्तिपूर्वं वदामः अहं वदामि भवन्तः अनुवदन्तु पङ्क्तिशः यथा धेनुसहस्रेषु वत्सो विन्दति मातरं यथा धेनुसहस्रेषु वत्सो विन्दति मातरम् तथा पुरा कृतं कर्म कर्तारम् अनुगच्छति तथा पुरा कृतं कर्म कर्तारमनुगच्छति चेते सहशयानेन गच्छन्तम् अनुगच्छति शेते सह शयानेन गच्छन्तमनुगच्छति नराणां प्राक्तनं कर्म तिष्ठेत्वथ सहात्मना नराणां प्राक्तनं कर्म तिष्ठेत्वत सहात्मना यथा छायातपौ नित्यं सुसम्बद्धौ परस्परं यथा छाया तपो नित्यं सुसम्बद्धौ परस्परम् एवं कर्म च कर्ता च संशिष्टा वितरेतरम् एवं कर्म च कर्ता च संश्लिष्टा वितरेतरम् इदानीम् अन्तिमम् अहम् एथा इति वदामि भवन्तः सर्वे यथा इति आरभ्य सर्वं भवन्तः एव वदन्तु श्लोकत्रयं भवन्तः सर्वे वदन्तु यथा धेनुसहस्रेषु वत्सो विन्दति मातरम् तथा पुरा कृतं कर्म कर्तारमनुगच्छति शेते सह शयानेन गच्छन्तमनुगच्छति नराणां प्राक्तनं कर्म तिष्ठेत्पथात्मना
यथा छाया तपो नित्यं सुसम्बद्धौ परस्परम् एवं कर्म च कर्ता च संश्लिष्टा वितरेतरम्। धन्यवादः। इदानीम् अत्र एतत् सर्वं शास्त्रयुक्तं वाक्यमस्ति एतत् सर्वं। परन्तु कस्मिन् सन्दर्भे वयम् उपयोगं कुर्मः जीवने इति ज्ञानम् आवश्यकं किल? कदाचित् जीवने किं भवति, कस्मिन् सन्दर्भे किं कर्तव्यम्, अनुष्ठानं किम् इति ज्ञानम् आवश्यकं। तदेव अत्र अस्माकं लाभः भवति। विष्णुशर्मणा तत् अत्र उपस्थापनं भवति। अग्रे पश्यन्तु। भार्या किं भवति, सौमिलकं, तस्मात् एतत् शास्त्रवाक्यं, शास्त्रयुक्तं वाक्यम् अस्ति इति कारणात् भवान् तस्मात् अत्रैव व्यवसायपरो भव। इत्युक्ते कार्यरतः, यथा पूर्वं कार्यं करोति, विविधपट्टरचना रञ्जितवस्त्राणि उत्पादयति किल, तथा व्यवसायपरो अत्र एव भवतु इति वदति भार्या। कौलिकः वदति, इदानीं पश्यतु, दट् इस् नदीतटम् एकम्, इदानीं कौलिकस्य नदीतटं भवति अग्रे। प्रिये न सम्यक् उक्तं भवत्या इति वदति। अभिहितम् इत्युक्ते उक्तम्, अभिधानम् इत्युक्ते नाम, अभिहितम् इत्युक्ते उक्तं। प्रिये न सम्यक् अभिहितं भवत्या। एतादृशमपि वाक्यानि जीवने अस्माकम् उपयोगं भवति। प्रिये इति, प्रियतमा इति, एतादृशमस्ति भद्रे, एवं सर्वं जीवने अपि वयं संस्कृतसम्भाषणं कर्तुं वयं शक्नुमः। इदानीम् एषः किं वदति, सौमिलकः, कौलिकः किं वदति, न सम्यक् अभिहितं भवत्या, व्यवसायं विना कर्म न फलति। इत्युक्ते इदानीं यत् भवितव्यं तत् भवति, पुरा कृतं यत् भवति तदेव भवति, किमर्थं अधिकं किमपि न प्राप्नोति इति सा वदति। एषः किं वदति, प्रयत्नेन व्यवसायं विना कर्म न फलति इति। दिस् इस् एन् अदर् बैंक, द opposite side. So these two sides they take, and Vishnu Sharma gives us that knowledge between these two arguments. Okay, so that is why his presentation is just amazing, Vishnu Sharma's. But it takes a while to stay focused, to understand what exactly he's, because what he wants to drive the point comes within us. It won't be said in exact words. He'll give us two banks of the river, and he puts us in between with these thoughts. And each one of us will get our own um, revelation inside. So that's what happens with Panchatantra. व्यवसायं विना कर्म न फलति, एषः वदति। उक्तं च, इदानीं सुभाषितमस्ति अत्र, यथा एकेन न हस्तेन तालिका सम्प्रपद्यते। इदानीं तालिका इत्युक्ते करतालं वा तालं वा वदम्, एकेन हस्तेन शब्दः न सम्पद्यते किल, एकेन हस्तेन शब्दः न सम्पद्यते, करतालमपि तालिका अपि न सम्प्रपद्यते। तथा उद्यम परित्यक्तं न फलं कर्मणः स्मृतम्। यत्र कर्मणः उद्यम भवति तत्रैव फलं भवति। उद्यम परित्यक्तं फलं कदापि न भवति। फलं स्वयमेव न कदाचित् आगच्छति, यत् भवितव्यं तथा भवति, तथा न भवति इति वदति एषः। सो दीस् आर् द टू आपोजिट आर्ग्युमेंट्स। उद्यम परित्यक्तं न फलं कर्मणः स्मृतम् इज व्हाट ही सेज। पश्य कर्मवशात् प्राप्तं भोज्यकाले अपि भोजनं। कर्मवशात् प्राप्तं भोजनं भवति किल, भोज्यकाले अपि हस्त उद्यमं विना मुखे गच्छति वा भोजनम् इति पृच्छति।
हस्त उद्यमं विना वक्त्रे, वक्त्रम् इत्युक्ते मुखे, प्रविशेत्, प्रविशति वा भोजनं? न प्रविशेत् कथञ्चन इति वदति। प्रविशेत् न कथञ्चन। हस्त उद्यमं तेन एव भोजनं भवति। भोज्यकाले कर्मवशात् प्राप्तं यत् भोजनं भवति, भोज्यकाले अपि हस्त उद्यमं विना वक्त्रे न प्रविशेत् कथञ्चन, प्रविशेन्न कथञ्चन इति वदति। इत्युक्ते उद्यमम्, उद्योगः आवश्यकः। उद्योगः, पुरुषः उद्योगी भवति चेत् फलं भवति इति वदति। एतदपि भवन्तः सर्वे जानन्ति। तथा च उद्योगिनं पुरुषं सिंहमुपैति लक्ष्मीः, दैवं हि दैवमिति का पुरुषा वदन्ति, दैवं निहत्य कुरु पौरुषमात्मशक्त्या, यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः इत्यपि भवन्तः स्मरन्ति। उद्योगिनं पुरुषसिंहं, यः पुरुषसिंहः भवति, ते पौरुषं यस्य भवति मनुष्यस्य, उद्योगी यः मनुष्यः भवति, तमेव लक्ष्मीः उपैति, प्राप्नोति। दैवं हि दैवं दैवं हि दैवम् इति का पुरुषा वदन्ति इत्युक्ते दैवकारणात् अत्र भवति, प्रयत्नः न आवश्यकं, भवितव्यमेव भवति इति तादृशचिन्तनेन का पुरुषा वदन्ति इत्युक्ते धीराः न, अधीराः का पुरुषाः तथा वदन्ति। दैवं निहत्य कुरु पौरुषम् आत्मशक्त्या इति वदति। यत्ने कृते यदि न सिद्ध्यति को अत्र दोषः इति। अत्र पदानामपि ज्ञानं प्राप्तुं किञ्चित् अत्र पश्यामः। अत्र अस्ति अभिहितम्, अभिहितम् इत्युक्ते कथितम्, उक्तं। पुनः व्यवसायं विना इत्युक्ते उद्योगं विना इति अस्ति। तालिका इत्युक्ते हस्तताली, हस्तताली यत् हस्तद्वयेन शब्दः यत् भवति तद्। वक्त्रम् इत्युक्ते मुखम्, एतदपि। इदानीम् अत्र पदानां ज्ञानं वयं प्राप्नुमः। उद्योगिनम् एतत् सर्वं वयं पश्यामः। अत्र लक्ष्मीः इत्युक्ते श्रीः, धनम् इति। उद्योगिनम् इत्युक्ते व्यवसायिनं पुरुषम् इति। दैवम् इत्युक्ते भाग्यं, भाग्यं, अदृष्टं, लक्, फार्चून् इत्यादि तथा न मन्तव्यम् इति। का पुरुषाः वदन्ति, धीराः न वदन्ति। धीराः, दे डोंट डिपेंड ऑन फार्चून, दे क्रिएट फार्चून इति वदति। का पुरुषः इज दे आर नॉट धीरास, they just say that we don't have to do anything, whatever happens will happen, what needs to happen will happen. We, that's kapurusha vadanti. So धीराः तथा न वदन्ति इति। इदानीं दैवं निहत्य परित्यज्य, so दैवं निहत्य is the, it's all because of the nature that will happen. They don't rely on that. Parityajya, it will happen by itself. That parityajya, nihatya is parityajya, tattva, atmashaktya, swashaktya, paurusham, purushartham, te tata kurvanti. Daivam nihatya kuru paurusham atmashaktya. Your own self-effort. Self-effort is how dhiraha karyam kurvanti. Yudhishthira was also like that. Because Yudhishthira, when Krishna says, Aham sarvam etat, this entire yuddham, in one hand I can win for you, I will get all the Rajyam back, he says when he was in the forest. He tells all Pandavas, don't be sad. But Yudhishthira says, no, don't do that, because he wants to gain with his own two hands entire win of the war. That much, how much he was. That's how dhiras are always like. Atma Shaktiya, by my self effort, I'll get it done. That's what he says.
but you are there to support us. That is, he is grateful and thankful. But this is the power of this word. Paurusham Atma Shaktiya. Daivam nihatya kuru paurusham Atma Shaktiya. Yatne krute yadi nasidhyati kotra doshaha. So in the effort, there is joy. But if the result is not happening in the effort, then there is no dosha in that. Nobody can find fault with that. When there is an effort, then there is no result. Nobody can find fault with it. But there is no effort and no result. That is danger. Everybody will show there is something wrong with this, and there is a nindaspadam bhavati tada. Dosha bhavati, ninda bhavati, sarvam bhavati. Parantu yatra 100% effort bhavati, then there's no result, that is quite all right. So that is the knowledge he teaches us. And this is coming from parampara. Look how stable it puts us in life. Simple things, most of us know, but reiteration makes us like confident in our approach. So again, this entire Panchatantra makes us extremely confident, extremely stable in our paths. That's all this does. तर्हि उद्योगिनं पुरुषं सिंहमुपैति लक्ष्मीः दैवं हि दैवम् इति कापुरुषा वदन्ति दैवं निहत्य कुरु पौरुषम् आत्मशक्त्या यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः इति उक्तं भवति एतत् समाप्तम् इदानीम् अग्रे अपि भवन्तः सर्वे जानन्ति एतत् बहु प्रसिद्धम् अस्ति एतत् उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सिंहस्य सुप्तस्य प्रविशन्ति मुखे मृगाः इति भवन्तः जानन्ति एतत् यत्र उद्यमः भवन्ति उद्यमेन हि सिद्ध्यन्ति कार्याणि केवलं मनोरथैः इत्युक्ते स्वप्ने वयं पश्यामः एतत् धनं सम्पादनानन्तरम् अहं गृहं निर्माणं करोमि एतत् क्रीणामि एतत् करोमि यदि धनमस्ति चेत् सर्वं मनोरथाः भवन्ति स्वप्ने यत् चिन्तयन्ति तैः मनोरथैः तैः स्वप्नचिन्तनैः कार्याणि सिद्ध्यन्ति वा न सिद्ध्यन्ति किल उद्यमः एव आवश्यकं गेट् अप् एण्ड् डू इस् वाट् आवश्यकं भवति एतत् चिन्तनेन किमपि न भवति किल तत् भवन्तः श्रुतवन्तः उद्यमेन हि सिद्ध्यन्ति वदतु भव्या नास्ति महोदय पठति वा? सर्वे जानन्ति किल एतत् आं श्लोकम् महोदय जानीमः L1 स्तरे एव पाठयति तर्हि कोऽपि वदन्तु अत्र न हि सिंहस्य सुप्तस्य प्रविशन्ति मुखे मृगाः केवलम् अर्थं वदन्तु एनिवन् श्लोकस्य अर्थं वदतु कृपया तत्र परिश्रमेण एव कार्याणि वयं साधयितुं शक्नुमः केवलं मनश्चिन्तनेन तत्र मनसः चिन्तनेन तत्र कार्याणां सफलतां न प्राप्नुमः वयं तत्र मृगाः स्वयं तु आगत्य सिंहस्य मुखे तु तत्र न आपतन्ति एव तत्र सिंहः तु मृगयन् एव तत्र तत्र भोजनं तत्र मृगयन् एव सः प्राप्तुं शक्नोति तर्हि तस्यापि प्रयत्नः आवश्यकः भवति सर्वत्रापि तथैव भवति सम्यक् सम्यक् उक्तम् अत्र सिंहस्य सुप्तस्य यदि सिंहः सुप्तः भवति चेत् सर्वे यथा भवती उक्तवती सर्वे मृगाः मुखे प्रविशन्ति वा यदा सिंहः उद्यमेन पौरुषेण अग्रे एकं पदं स्थापयति तदा एव कार्यसिद्धिः भवति इति एतत् सम्यक् उक्तम् उद्यमेन विना राजन् न सिद्ध्यन्ति मनोरथाः कातराः इति जल्पन्ति यत् भाव्यं तद्भविष्यति धीराः न वदन्ति यद् भाव्यं तद् भविष्यति इति केवलं कातराः एव वदन्ति तथा इति वत् पुनः अत्र पदानां ज्ञानं प्राप्तुं वयम् अत्र पश्यामः मनोरथैः वाञ्छितैः यथा भव्या महोदय उक्तवती सुप्तस्य निद्रस्य मृगाः इत्युक्ते हरिणाः इत्यादि भोजन यत् सिंहस्य भोजनं भवति तत् अग्रे कातराः इत्युक्ते कापुरुषाः ये न धीराः इति
धीराः इत्युक्ते यस्य धी अस्ति, यस्य स्थैर्यं धैर्यम् इत्यादि ज्ञानम् इत्यादि भवन्ति तत् जल्पन्ति इत्युक्ते तथा उद्यमेन न उपालभ्यः इत्युक्ते न अधिक्षेप्यः इति यतः तत्र असाफल्ये दैवान्तरितपौरुषः इति पश्यामः इदानीं तत्र विषये। अन्यः अपि अस्ति खलु। वदतु, कृपया वदतु। तत्र योजनानां सहस्राणि याति पिपीलिकाः अगच्छन् वैनतेयोऽपि पदमेकं न गच्छति इति। तदपि सत्यं सत्यं। किञ्चित् विशदीकरोतु तत्र। महोदय, यदा तत्र पिपीलिकाः तु मन्दरूपेण एव तत्र भूमौ एव तत्र गच्छन्ति, भूम्या एव गच्छन्ति, तदा तु ते तु यत्र यद्यपि बहु मन्देन गच्छन्ति तथापि ते सहस्रयोजनानि तत्र पारयितुं शक्नुवन्ति। किन्तु यत्र गरुडः अस्ति, वैनतेयः अस्ति, यदि सः एकस्मिन्नेव कोणे उपविश्य तत्र तिष्ठति चेत्, इत्युक्ते अग्रे न गच्छति चेत् पदमेकं तत्र तस्य तु अगच्छन् वैनतेयः यः तु न गच्छति, तादृशवैनतेयः तु यद्यपि आकाशे दयितुं शक्नोति तथापि सः एकपदमपि सः तेन पारयितुं न शक्यते इति। सत्यं। दशकूर्मस्य कथा अस्ति खलु। वदतु, किञ्चित् वदतु महोदय, विस्तरेण वदतु। शशकूर्मः कः प्रथमं गच्छति इति पन्द्यः करोति कुर्वतः। अनन्तरं शशः गच्छति, कूर्मः अपि गच्छति। शशः पश्यति कूर्मः बहु दूरे अस्ति, पृष्ठतः अस्ति। अतः सा निद्रां करोति। वृक्षस्य अधः उपविश्य निद्रां करोति, बहु समयः अस्ति इति मत्वा। अनन्तरं कूर्मः मन्दं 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 गत्वा अग्रे सरति। अग्रे गत्वा प्रथमं लक्ष्यं प्राप्नोति। अनन्तरं शशः निद्रातः उत्थितः अभवत्। अनन्तरं सः पश्यति कूर्मः अग्रे गत्वा लक्ष्यं प्राप्तवान् इति। सत्यम्। एवं भवद्भिः सम्यक् अभिहितम् इत्युक्ते सम्यक् उक्तम्। एतदेव एवमेव भवति। इदानीं कातराः इत्युक्ते ये अलसपुरुषाः भवन्ति, आलस्यं कुर्वन्ति, पुनः भीताः भवन्ति। अग्रे कार्यं कुर्मः चेत् किञ्चित् भीताः भवन्ति, पृष्ठतः एव तिष्ठन्ति, अग्रे न गच्छन्ति। एवं यथा वैनतेयः तत्रैव कातर इत्युक्ते अलसः रूपेण तत्रैव तिष्ठमानः गरुडः, पुनः शशकः अपि तथैव यत्र तादृशम् आलस्यं वा अथवा भीतः वा, ते कातरापुरुषाः, धीराः न, प्रयत्नशीलाः न, यत्नशीलाः न, यत्नशालिनः न, तथा। एवं यत् ते किं वदन्ति कातराः, यद् भाव्यं तत् भविष्यति, किमर्थं प्रयत्नं कुर्मः इति तादृशं, तथा न कर्तव्यम् इति। एषः भवति सौमिलकः। इदानीम् अग्रिमश्लोकं पश्यामः। अत्र पश्यन्तु। स्वशक्त्या कुर्वतः कर्म न चेत् सिद्धिं प्रयच्छति। यदि सिद्धिं न प्रयच्छति इत्युक्ते कर्म यदि सिद्धिं न ददाति, प्रयच्छति इत्युक्ते ददाति, यदि कर्म न सिद्धिं ददाति, कुर्वतः प्रयत्नं कुर्वतः, स्वशक्त्या कुर्वतः इत्युक्ते अतीव वयं प्रयत्नं कुर्मः चेत् तत्र पुमान् इत्युक्ते मनुष्यः, इत्युक्ते उद्यमशीलमनुष्यः पुमान् तत्र न उपालभ्यः इत्युक्ते निन्दास्पदं तथा निन्दा न कर्तव्यः, निन्दा न करणीया इति भवति। न उपालभ्यः इत्युक्ते तत्र निन्दा न भवेत् इति। उपालभ्य इत्युक्ते
सेन्शर्ड् निन्दा भवितव्यम् इत्येव अस्ति अत्र। परन्तु यत्र स्वशक्त्या प्रयत्नः अतीव भवति तत्र न उपालभ्यः पुमान् तत्र दैवान्तरितपौरुषः। Why the result did not happen? Because bhagyam, then daivantarita purusha. It is how it is a combination of daivam, like luck and effort. So this confusion always exists for many. Is it luck or is it effort? Why does the result come? That question always is a question that happens in every century, every decade. Somebody will ask someone this question. This is always a difficult question, and many people, many intellectuals have tried to answer this. So in Mahabharata also, Draupadi answers this question so very well. She tells a story in Mahabharata also. We'll see if we have some time later. But for now, I think we are at we are up time. इदानीं समयः अतीतः, अतः मङ्गलश्लोकम् उक्त्वा वयम् अग्रिमसप्ताहान्ते पुनः अनुवर्तयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। शुभदिनं। कृपया किञ्चित् पुनः एकवारं वदतु जाह्नवीशिबिरविषये। आं महोदय, लेबर् डे वीकेण्ड् सेप्टेम्बर् 1 भवति खलु, तस्मिन् समये तत्र अस्माकं जाह्नवी शिबिरं प्रवर्तते। तत्र आगस्ट्